श्रीगणेशाय नमः। अथ श्री गणेश हृदय कवच। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देव देवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवाम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदाम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गं बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदम् अभयदं बाहुभिर्धारयन्तं शक्त्यायुक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचं गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिः उदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं। जानुनी च गणाधिपः। जङ्घे जयप्रदः पातु गुल्फौ मेधोर्जटे प्रियः। चरणौ दुर्जयः पातु साङ्गं मे गणनायकः। आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्याम् उमासुतः। नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धीशो ईशान्यां ईशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागोक्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा। एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः। सिद्धिदः कीर्तिदं देवी प्रपठेन्नियतः शुचिः। एककालं द्विकालं वा त्रिकालं वापि भक्तितः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते। सर्वपापविनिर्मुक्तो जायते भुवि मानवः। यं यं कामयते मर्त्यः सुदुर्लभमनोरथा। तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः। मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं। स्मरणादेव जायन्ते नात्र कार्या विचारणा। सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं। सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं। धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमां। न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित्। भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम्। एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम्। यो धारयेन्महेशानि न विघ्नैः अभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदां। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीगणेशार्पणमस्तु। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने। कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच। भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा। वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवाम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः। तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गं बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदम् अभयदं बाहुभिर्धारयन्तं शक्त्यायुक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचं गणेशो मे शिरः पातु फालं पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कण्ठं पातु मदोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपतिः उदरं मे महोदरः। नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। ऊरू मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातु साङ्गं मे गणनायकः। आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणश्यां उमासुतः। नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धीशो ईशान्यां ईशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागोक्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा। एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः। सिद्धिदः कीर्तिदं देवी प्रपठेन्नियतः शुचिः। एककालं द्विकालं वा त्रिकालं वापि भक्तितः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते। सर्वपापविनिर्मुक्तो जायते भुवि मानवः। यं यं कामयते मर्त्यः सुदुर्लभमनोरथा। तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः। मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं। स्मरणादेव जायन्ते नात्र कार्या विचारणा। सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं। सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं। धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम्। न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित्। भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम्। एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम्। यो धारयेन्महेशानि न विघ्नैः अभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदां। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीगणेशार्पणमस्तु। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने। कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा। वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवाम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदम् अभयदं बाहुभिर्धारयन्तं शक्त्यायुक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचं गणेशो मे शिरः पातु फालं पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कण्ठं पातु मदोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपतिः उदरं मे महोदरः। नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। ऊरू मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातु साङ्गं मे गणनायकः। आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्याम् उमासुतः। नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु। वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धीशो ईशान्यां ईशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवा गोक्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा। एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः। सिद्धिदः कीर्तिदं देवी प्रपठेन्नियतः शुचिः। एककालं द्विकालं वा त्रिकालं वापि भक्तितः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते। सर्वपापविनिर्मुक्तो जायते भुवि मानवः। यं यं कामयते मर्त्यः सुदुर्लभमनोरथा। तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः। मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं। स्मरणादेव जायन्ते नात्र कार्या विचारणा। सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं। सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं। धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम्। न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित्। भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम्। एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम्। यो धारयेन्महेशानि न विघ्नैः अभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदां। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीगणेशार्पणमस्तु। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने। कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा। वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवाम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदाम्। यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायक न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गं बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदम् अभयदं बाहुभिर्धारयन्तं शक्त्यायुक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचं गणेशो मे शिरः पातु फालं पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कण्ठं पातु मदोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपतिः उदरं मे महोदरः। नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। ऊरू मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातु साङ्गं मे गणनायकः। आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणश्याम् उमासुतः। नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धीशो ईशान्यां ईशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवा गोक्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडो। सन्ध्ययो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा। एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः। सिद्धिदः कीर्तिदं देवी प्रपठेन्नियतः शुचिः। एककालं द्विकालं वा त्रिकालं वापि भक्तितः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते। सर्वपापविनिर्मुक्तो जायते भुवि मानवः। यं यं कामयते मर्त्यः सुदुर्लभमनोरथा। तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः। मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं। स्मरणादेव जायन्ते नात्र कार्या विचारणा। सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं। सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं। धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमाम्। न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित्। भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम्। एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम्। यो धारयेन्महेशानि न विघ्नैः अभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदां। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीगणेशार्पणमस्तु। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने। कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा। वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवाम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां। यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः। तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमवाप्नोति। मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः। तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप् छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गं बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदम् अभयदं बाहुभिर्धारयन्तं। शक्त्यायुक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं। देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचं गणेशो मे शिरः पातु फालं पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कण्ठं पातु मदोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपतिः उदरं मे महोदरः। नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। ऊरू मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातु साङ्गं मे गणनायकः। आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्याम् उमासुतः। नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धीशो ईशान्यां ईशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवा गोक्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां। धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा। एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदः कीर्तिदं देवी प्रपठेन्नियतः शुचिः। एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते। सर्वपापविनिर्मुक्तो जायते भुवि मानवः। यं यं कामयते मर्त्यः सुदुर्लभमनोरथा तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः। मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा। सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमां न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित्। भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम्। यो धारयेन्महेशानि न विघ्नैः अभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदां पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीगणेशार्पणमस्तु। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा। वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवाम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि। कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप् छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गं बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदम् अभयदं बाहुभिर्धारयन्तं शक्त्यायुक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचं गणेशो मे शिरः पातु फालं पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कण्ठं पातु मदोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपतिः उदरं मे महोदरः। नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। ऊरू मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातु साङ्गं मे गणनायकः। आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्याम् उमासुतः। नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धीशो ईशान्यां ईशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवा गोक्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः। सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः। धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा। एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः। सिद्धिदः कीर्तिदं देवी प्रपठेन्नियतः शुचिः। एककालं द्विकालं वा त्रिकालं वापि भक्तितः। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते। सर्वपापविनिर्मुक्तो जायते भुवि मानवः। यं यं कामयते मर्त्यः सुदुर्लभमनोरथा। तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः। मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं। स्मरणादेव जायन्ते नात्र कार्या विचारणा। सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं। सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं। धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमां। न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित्। भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम्। एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम्। यो धारयेन्महेशानि न विघ्नैः अभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदां। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीगणेशार्पणमस्तु। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने। कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा। वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवाम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां। यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि। त्रिकालमेककालं वा ये पठन्ति सदा नराः। तेषां क्वापि भयं नास्ति सङ्ग्रामे सङ्कटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः। तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गं बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदम् अभयदं बाहुभिर्धारयन्तं शक्त्यायुक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचं गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिः उदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातु साङ्गं मे गणनायकः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्याम् उमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यां ईशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदः कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं। षण्मासान्नात्र संशयः। मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा। सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम्। न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम्। यो धारयेन्महेशानि न विघ्नैः अभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदां। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीगणेशार्पणमस्तु। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा। वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवाम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदां यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गं बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदम् अभयदं बाहुभिर्धारयन्तं शक्त्यायुक्तं गजास्यं। पृथुतरजठरां नागयज्ञोपवीतां देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचां गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिः उदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातु साङ्गं मे गणनायकः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्याम् उमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्यां ईशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदः कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथा तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवीं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणां धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमाम्। न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः। एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम्। यो धारयेन्महेशानि न विघ्नैः अभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदां। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। श्रीगणेशार्पणमस्तु।